नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। अद्य तत्र गतदिने अहः इति नाम स्वीकृत्य चर्चां कृतमासीत्। सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः। सुरेशः सुराणाम् ईशः। सुराः इत्युक्ते सुरशब्दस्य कः अर्थः? देवाः इति वदन्ति, किन्तु सुर इत्येव किमर्थं? सुरान्ति इति सुराः अच्छे चीज को लाते हैं, इसलिए सुरा। शरणम शरणाति दुःखम इति शरणम, दुख को नाश करता है। भवनम आश्रयः इत्यपि अर्थः अस्ति, दुख को जो निवारण करता है वही शरण है। छदः शेल्टर् इत्यपि अर्थः अस्ति। पुनः रोगिणः वैद्यः शरणं, रोगिणां वैद्यः शरणं, अज्ञानां ज्ञानी शरणम्, एवमेव तत्र भवन्ति। आर्तानां दुःखी जनानाम् अथवा यत्किमपि दुःखमस्ति तत् सर्वेषां शरणं भगवान् एव इत्येवं चर्चितं। पुनः शर्म इत्युक्ते आनन्दः इति एवं। शर्म शब्दस्य अर्थः आनन्दः। विश्वरेताः विश्वस्य सम्पूर्णविश्वस्य मूलकारणत्वात् विश्वरेताः। रेतस् इति तत्र अन्तिमः धातुः, येन अग्रे जन्मः भवति। पितुः पुनः मातुः तत्र धातोः संयोगेन जीवः भवति, सः रेतः। विश्वरेताः इत्युक्ते विश्वस्य कारणम् इत्येवम् अर्थे अत्र दत्तमासीत्। पुनः प्रजाभवः, प्रजोत्पत्ति, प्रजायाः उत्पत्तिः एतस्मादेव भवति। सारे विद्यमान प्रजात वस्तुओं का उत्पत्ति यहाँ से ही होता है, एतदर्थं प्रजाभवः इति चर्चितं। पुनः अहः इत्युक्ते दिनम् इत्यर्थः। अहः एतद्विषये कोशे वयं न दृष्टवन्तः। अहश्च रात्रिश्च इति पुनः अहोरात्रम् इत्यपि वदन्ति, इत्युक्ते दिनं डे नैट् इति। अह अह इति शब्दः न मिलति। अहस् अम्हस् इति वा? अ इति शब्देन बहवः शब्दाः, अम् इति किमपि अस्ति, अत्र कोशे न मिलति अह इति शब्दः। गच्छति, अस्तु, दिनम् इत्येव अर्थः अस्ति। यथा सूर्यः यत्र यत्र गच्छति तत्र तत्र दिनं भवति, तथैव परमात्मा यत्र यत्र अस्ति तत्र तत्र दिनम् अवश्यं भवति इति। रात्रिकालेऽपि दिवाकाले बाह्ये विद्यमानः सूर्यः सर्वज्ञान हेतुः अस्ति, सभी वस्तुओं का ज्ञान के लिए वही कारण है। यथा सह सर्वं प्रकाशयति, सब कुछ प्रकाशित करता है, किंतु रात्रौ यह अनुभवः भवति, शब्दादिकं यत् श्रूयते तस्य प्रकाशकः कः, उसको प्रकाश करने वाला कौन है? अंधकारस्य दर्शनार्थं कस्य प्रकाशः अपेक्षते? अंधकार किसके प्रकाश से दिखता है? अथवा अंधकारः भवतु अथवा अन्यत् किमपि भवतु, यथा सूर्यः स्वयमेव कस्य प्रकाशेन दृश्यते? स्वस्यापि प्रकाशः अस्ति, पुनः तत्र आत्मप्रकाशेन सर्वं दर्शनं भवति रात्रिकाले अपि। पुनः निद्रायाः काले निद्रायाः यः अनुभवः अस्ति तस्य प्रकाशकः कः, उसको प्रकाश करने वाला कौन है? तदपि ज्ञायते किल, निद्रायाः अनुभवः अपि। उत्थानानन्तरं निद्रा सम्यक् जाता इति ज्ञायते, तर्हि तस्यापि कश्चन प्रकाशकः अस्ति। तत्र
तत्र सूर्यः अस्ति, अतः दिनम् अस्ति। दिनम् इत्युक्ते चलति खलु संसारः, कथं चलति? परमात्मप्रकाशेण एव चलति। परमात्मप्रकाशः अस्ति, अतः दिनम् अस्ति, सृष्टिः अस्ति। पृथिवी किमर्थं भ्रमति? अत्र दिनम् अस्ति, परमात्मप्रकाशः अस्ति, अतः दिनम् अस्ति, अतः निरन्तरं सृष्टिः भ्रमति। यदि रात्रिः भविष्यति, अहो रात्रिः भविष्यति, तर्हि सृष्टिः इत्येव नास्ति अत्र। एतदेव तत्र पूर्वम् उक्तमासीत् खलु, भगवद्गीतायां चर्चितमासीत् खलु। तत्र कोऽपि श्लोकः अस्ति खलु, एक श्लोक है ना, तत्र यः जागर्ति तस्यां जागर्ति संयमी, यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः इति आगच्छति खलु। सा निशा इत्युक्ते सर्वेषां निद्रायाम् एषः जागृतः भवति, सभी के निद्रा में ये जागृत होता है। एतस्य सर्वेषां जागृतिः एतस्य कृते निद्रा अस्ति। एवं श्लोकः स्मरन्ति वा? तत्र प्रायशः द्वितीय अध्याये अस्ति, मम समीपे पुस्तकं द्वितीये तृतीये अध्याये अस्ति प्रायशः द्वितीय अध्याये अस्ति। या निशा सर्वभूतानां तस्यां जागर्ति संयमी, जो सारे भूतों का निशा रात्रि है, उसमें ये जागृत होता है। सर्वेषां रात्रिः कुत्र अस्ति? परमात्मज्ञाने रात्रिः अस्ति। इत्युक्ते परमात्मज्ञानस्य प्रकाशः अधुना नास्ति, परमात्मज्ञानम् अधुना नास्ति। तत्र एषः जागर्ति। कः जागर्ति? ये मुनिः या निशा सर्वभूतानां तस्यां जागर्ति संयमी, यस्यां जागृति भूतानि, जिसमें सारे भूत जागृत है, सा निशा पश्यतो मुनेः, वो इसके लिए निशा है। इत्युक्ते एतदेव तस्य तस्मै अंधकारः। यत् ज्ञानं लोकज्ञानम् अस्ति, लोकज्ञानेन यत् चलति तदेव अंधकारः, रात्रिः। आत्मज्ञानम् यदस्ति तत् दिनम् इत्येवम् अर्थे तत्र आसीत्। अस्माकं कृते आत्मज्ञानम रात्रि, अज्ञानियों के लिए, हमारे लिए आत्मज्ञान रात्रि है, लोकज्ञाने दिनम् अस्ति। इत्युक्ते अत्रैव परमात्मप्रकाशः लोकज्ञाने दृश्यते। यथा सूर्ये विद्यमानः शक्तिः, वयं सूर्यं पश्यामः, परमात्मा अत्र आगतः। इत्युक्ते परमात्मप्रकाशः लोके अस्ति, तर्हि लोकं वयं पश्यामः। किन्तु यः धीरः मुनिः अस्ति, तस्य कृते परमात्मप्रकाशः कुत्र भवति? आत्मनि, आत्मवस्तुनि भवति। लोके तस्य तत्र परमात्मप्रकाशः न भवति इति। इत्युक्ते यथा भवन्तः अमेरिका मध्ये तिष्ठन्ति, अहम् अत्र भारते तिष्ठामि। अमेरिका मध्ये विद्यमानाः एवमेव सामान्यतया एवमेव जगत् अस्ति इति चिन्तयामः चेत्, एकत्र ज्ञानी अस्ति, एकत्र अज्ञानी अस्ति, एक जगह ज्ञानी है, एक जगह अज्ञानी है। किंतु परमात्म प्रकाशः द्वयोः कृते भवति, दोनों के लिए होता है। तर्हि ज्ञानीनां कृते तत्र आत्मवस्तुनि एव प्रकाशतः भवति, अज्ञानीनां कृते लोके एव प्रकाशितः सः भवति इति। प्रकाशं ददाति, लोक में प्रकाश देता है। किन्तु क्षम्यताम्, एकम् अस्ति किल, पुरुषसूक्त अपि तदेव अस्ति, अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ यातमिति। अहोरात्रौ पार्श्वे नक्षत्रं, तस्य अर्थम् अहं न जानामि। अहोरात्रो पार्श्वे इत्युक्ते तस्य एकः शोल्डर् इति अस्ति किल, एक रात्रि पुनः एकदिनम्। एकं तस्य शोल्डर्स्, अहः रात्रिः इति। अहः पुनः रात्रि, एकः अहः एकः रात्रि इति। पुनः नक्षत्राणि रूपम्।
नक्षत्राणि सर्वे तस्य रूपमस्ति। ओहो। अश्विनौ व्याप्तं हम्म। तस् अश्विनी देवाः तस्य मुखमस्ति। हाँ। इष्टं मनुष्याणाम् अमुं मनुष्याणां सर्वं मनुष्याणाम्। हम्म। इत्युक्ते मनीषाणाम् इत्युक्ते आम्, सर्वं ददातु अस्माकं कृते सर्वं सुखं ददातु इति इष्टं ददातु हा। सुखं ददातु। हम्म। तर्हि अस्तु अहोरात्रि तत्र अस्ति इति। तत्र अस्ति इति। तर्हि अहः इत्युक्ते स्वयमेव तत्र प्रकाशः इति। तत्र लौकिकपदार्थं द्रष्टुमपि कश्चन प्रकाशः अपेक्षते, पारमार्थिकं द्रष्टुमपि प्रकाशः अपेक्षते। तर्हि परमप्रकाशः यः अस्ति सः तत्र अस्माकम् अज्ञानीनां कृते लोकमेव दिनमस्ति, ज्ञानीनां कृते आत्मज्ञानं दिनमस्ति। तर्हि सर्वत्र यत्र यत्र परमात्मप्रकाशः अस्ति तत्र तत्र दिनमस्ति, स्वयमेव सः दिनं दिवाकरः दिनं करोति अथवा स्वयमेव दिनं भवति इति। दिनम् आनयति एवं बहु इत्युक्ते दिनमेव स एव दिनं, वही दिन है, वही प्रकाश है, स एव प्रकाशः इति। अस्तु, अग्रिम शब्दः संवत्सरः इति। एतत् शब्दं श्रुत्वा तत्र एकनवतितमः नामः 91 नेम् नेम् अहः संवत्सरो व्यालः। तत्र संवत्सरः इति शब्दं श्रुत्वा किं ज्ञायते, किं स्मरणे आगच्छति? मम स्मरणे 60 संवत्सराणि सन्ति। 60 संवत्सरा। एकं संवत्सरं नाम तत्र एकं वर्षं भवति। तत्र चैत्रमासस्य प्रथम तत्र प्रथम्यादारभ्य दिनादारभ्य फाल्गुणमासस्य अंतिमदिनपर्यन्तं, फाल्गुन मास के अंतिम दिन तक चैत्र मास के पहला दिन से एकं संवत्सरं भवति इति। एक संवत्सर होता है इत्युक्ते एकं वर्षम् इति अस्ति स्मरणे। तर्हि 60 संवत्सराणि तत्र प्रसिद्धानि सन्ति। 60 संवत्सर प्रसिद्ध है, उसमें तत्र 60 संवत्सरेषु किमस्ति? 60 संवत्सरों में तत्र एकं बहूनि नामानि सन्ति। प्रभव, विभव, शुक्ल, प्रमोद, प्रजापति इत्येवं अन्ते तत्र क्षयः इत्येवम् अन्तिमः संवत्सरः। प्रथमः संवत्सरः प्रभवः इति, पहला संवत्सर का नाम प्रभवः। अंतिम संवत्सर का नाम 60 तत्र संवत्सरम् अन्तिमः क्षयः इति, अथवा अक्षयः इत्यपि वदन्ति। क्षय और अक्षय एवं द्वयमपि नाम अहं श्रुतवान्। तर्हि 60 संवत्सराणि यदा समाप्तानि भवन्ति, पुनः प्रभवादारभ्य संवत्सरगणना आरभ्यते। प्रभव से संवत्सर आरंभ होता है। तर्हि एवं तत्र क्रमः एतदेकं स्मरामि। संवत्सर इति विषये भवन्तः किमपि स्मरन्ति वा? आप लोग कुछ स्मरण में? तत्र विक्रम संवत्सर अपि भवति खलु? हाँ, विक्रम संवत्सरः इति। विक्रम 20 संवत्सर ऐसा भी होता है। तत्र किं यथा ईस्वी सदृशं भवति खलु? ईस्वी जैसा ही 2000 एतद् वर्षम् एवम्। अधुना पश्यामः चेत् संवत्सरः इत्युक्ते अद्य विक्रमसंवत् इति अस्ति, 2081 इति वदन्ति। शकसंवत् इति वदन्ति, 1946 शकसंवत्स् इति वदन्ति। पुनः कालीसंवत् इति किमपि अस्ति, 5125 संवत् इति। एवमेवं गणना अस्ति। तर्हि एतस्य सर्वस्य कः अर्थः अधुना तु अहं न जानामि।
तत्र संवत् इति शब्दस्य अर्थं पश्यामः। आदौ भवन्तां स्मरणे अन्यत् किमपि अस्ति वा संवत् इति? आप लोगों के स्मरण में कुछ है तो उसको देखकर बाद में ग्रंथ और किसी आचार्य के व्याख्यान को देखते हैं। अन्यत् किमपि अस्ति वा? संवत्, संवत्सरः नास्ति। अस्तु, अत्र किमस्ति? कालात्मना स्थितो विष्णुः संवत्सर इत्युक्तः। जो काल रूप से स्थित विष्णु, काल रूप में जो विष्णु स्थित है उसी को ही संवत्सरः एवं कथितमस्ति, ऐसा कहा गया है। एवं भाष्ये अस्ति, शङ्करभाष्ये। अधुना एकवारं कोशम् अवलोकयामः। कोशे किम् अस्ति इत्येवं पश्यामः। अहम् अन्विषामि। संवत्सर, तत्र संवत् इत्यपि शब्दः अस्ति, संवत्सरः इत्यपि शब्दः अस्ति। संवत्सरः पुल्लिङ्गस्य शब्दः। स वसन्ति ऋतवौ यत्र, स वसन्ति ऋतवौ यत्र सं वस निवासे, सं प्लस वस निवासे, वस धातुः अस्ति निवासार्थे। संपूर्वात् चित् इति किमपि अस्ति, वत्सरः इत्यमरः। संवसन्ति ऋतवो अत्र, हो संवत्सरः, जिसमें सारे ऋतु वास करते हैं, निवास करते हैं, उसको संवत्सर कहा जाता है। ज्ञातं वा? संवसन्ति ऋतवो अत्र संवत्सरः। ऋतु जहाँ निवास करते हैं उसको संवत्सर कहा जाता है। वस औ निवासे नाम्रीति सरः। सरः इत्युक्ते गच्छति इति वा? संवदति भवान् इति वेदो रूपो वा इति भारतः। पंचविध वत्सरांतर्गत प्रथम वत्सरः। 5 विध के वत्सर में प्रथम वत्सर, प्रथम संवत्सरः। यथा शकाब्दात्, शकाब्दी इति वदन्ति। शकाब्दात् पंचभिः शेषात्, शकाब्दात् पंचभिः शेषात् समाद्यादिषु वत्सराः। शकाब्दात्, शकाब्दम् इत्येवम् अस्ति। एवमेव पंचविधं भवति इति। समाद्यादिषु वत्सरः। संपरीदानुपूर्वाश्च, संपरीदानुपूर्वाश्च तथोदा पूर्वकामताः। एवं किमपि बहुविध नामानि सन्ति, सम्यक् पूर्वं न पठितवान् अथवा केनापि न श्रुतवान्, अतः अपरिचितम् इति दृश्यते। संवत्सरादि फलम विष्णु धर्मोत्तरे, संवत्सरादियों का फल विष्णु धर्मोत्तम में कहा गया है। शकाब्दात् पंचभिशेषात् समाद्यादिषु वत्सराः संपरीदानुपूर्वाश्च तथोदा पूर्वकामताः। अग्रे किमस्ति? संवत्सरे तथा दानम। संवत्सर में विष्णु धर्म ग्रंथ में संवत्सर के फल कुछ कहा गया है। संवत्सरे तथा दानम तिलस्य च महाफलम। संवत्सर में तिल के दान करने से महाफल मिलता है। परिपूर्वे तथा दानम यवानांच द्विजोत्तमाः। परिपूर्वे, परिपूर्वे इति शब्दस्य अहं न जानामि। यवानां, यवों का दान करना है। एवं किमपि अस्ति। इदा पूर्वे अन्नवस्त्राणाम्, इदा पूर्वे अन्नवस्त्राणां धान्यानाञ्चानुपूर्वके उदा संवत्सरे इत्युक्ते इदा संवत्सरे दानं रजतस्य महाफलं ज्योतिर्विदस्
त्विज्यमध्यात् ज्योतिर्वित् अस्ति अस्तु इज्यमध्यात् प्रभवादेश्च संभवम् ऊचुस्तद्वत् समाद्यादि वर्षाणामपि संभवम् इति मलमासतत्त्वम् इति किमपि अस्ति तत्र एवम् उदाहरणम् अस्ति एतस्य एक्स्पर्ट्स् अथवा एतस्मिन् अनुभवः येषां वर्तते अथवा ये सम्यक् पठितवन्तः ते वदेयुः एतद्विषये विवरणम् संवत्सर इति तत्र समानार्थकशब्दाः केचन सन्ति संवत्सर वत्सर अब्ध हायन शरत् संवत् इत्येवं शब्दाः पर्याय शब्दाः सन्ति षडमी ऋतवः पुंसि मार्गादीनां युगैः क्रमात् षडमी ऋतवः ये छह ऋतुएं जो है षडमी ऋतवः पुंसि मार्गादीनां युगैः क्रमात् संवत्सरो वत्सरो अब्धो हायनो स्त्री शरत्समाः इत्येवं छह ऋतुओं के जो योग होता है वो सब तत्र एक संवत्सरम् इति पूर्वे अब्धे पूर्वतरे अस्मिन् अब्धे पूर्वे अब्धे पूर्वतरे अब्धे अस्मिन् अब्धे इत्युक्ते अस्मिन् अब्धे इत्युक्ते इस संवत्सर में पूर्वे अब्धे पिछले संवत्सर में पूर्वतरे अब्धे इत्युक्ते तत्र पूर्व संवत्सरात् पूर्वम् इति कालः इति अस्ति संवत्सरः संवसन्ति ऋतवोऽत्र संवत्सरन् इति विभागः वत्सरे ज्योतिषोक्ते इदादि पञ्चकन्तर्गतम् वत्सरभेदे च इदावत्सर शब्दे दृश्यम् इति एवम् अस्ति संवत्सर आङ्ग्लभाषाणां ये इयर् वर्षम् इति सम वित् कम्प्लीट्ली वत्सरा इत्युक्ते अ इयर् वित् कम्प्लीट्ली अ इयर् सम वित् वस् टु अबीड् सरन् इत्युक्ते सब्स्टिट्यूटेड् फार् द फैनल् इति किमपि अस्ति संवत्सरः इयर् विक्रमादित्यास् एरा ओहो विक्रम संवत् नाम विक्रमादित्य कालादारभ्य इति एवम् अस्ति प्रायशः इत्युक्ते विक्रमादित्य कालात् आरभ्य कति वर्षाणि इति अधुना दृश्यते विक्रम संवत् इति 2081 इति विक्रम संवत् इति अस्ति अहं विक्रमादित्य सेरा इति एतत् कस्य व्याख्यानं न जानामि आप्टे कोशे अस्ति आप्टे कोश में है सही रूप से यही होगा क्या नहीं पता नहीं हम न जानामि द फर्स्ट ईयर इन द साइकिल ऑफ 5 years पहला ईयर वो 5 वर्षों के साइकिल में पहला ईयर को भी ऐसा कहा जाता है एन एपिथेट ऑफ शिवा APITHET इत्युक्ते EPITHET अर्थः कः जानन्ति वा epithet of Shiva, no? इत्युक्ते शब्दस्य कः अर्थः EPI? EPITHET इत्युक्ते अपरनाम. ओहो शिवस्य अपरं नाम इति अत्र अस्ति इम्प्रिसन्मेंट फॉर अ ईयर वैश्यः सर्वस्वदण्डः स्यात्
संवत्सर निरोधतः इति किमपि अस्ति। भ्रामि रिवाल्विंग इन अ ईयर, कंप्लीटिंग one revolution in a year, said of the sun मुखी। इत्युक्ते तत्र ओहो पञ्चविध संवत्सराः के सन्ति इति। एकं निरोधः भ्रमी मुखी ज्येष्ठ करः निरोधः। करः इति एकः संवत्सरः, निरोधः इति भ्रमी मुखी ज्येष्ठ। अहं न जानामि सम्यक् रूपेण किमपि अस्ति। पुनः फुल ईयर मंथ्स आर 360 डेज इति अत्र अस्ति। 12 और 13 मंथ्स, 12 अथवा 13 मासाः इति। अधिकमासः इति एकम् आगच्छति, जानन्ति खलु? एवं श्रुतमस्ति खलु भवद्भिः? आम्। एक अधिकमास, यथा कदाचित् भाद्रपदमासः द्विवारम् आगच्छति, 2 बार एवं। तर्हि अधिकमासः इत्यपि आगच्छति। 12 और 13 मंथ्स फॉर इयर्स। चतुर्वर्ष चतुष्टये एकवारम् आगच्छति अधिकमासः प्रायशः। तर्हि 13 मंथ्स 360 डेज इति अत्र अस्ति। ततः अधिकं न्यूनं भवेत्, अहं न जानामि। पुनः आफ्टर् इन् द कर्स् ऑफ फॉर year, after within a year, a year of the Vikrama era, Vikrama Samvat, for the Shaka, the first in a cycle 5 or 6 years. अहं न जानामि एतत् 5-6 year इत्यस्य cycle किम् अस्ति, अहं न जानामि। The year personified, having the new and full moon for eyes and presiding over the seasons। एवं अर्थाः सन्ति। पुनः एतस्य विषये वैदिक इंडेक्स ऑफ नेम्स एंड सब्जेक्ट्स, संवत्सरा, तिलक, द अरेबिक archaic home in the Vedas, argues that the Rigveda and the Atharva Veda, the plural tilak things denotes every year। एवं किमपि किमपि बहु अस्ति। अहं एतावत् प्रायशः संवत् इति विषये कोशे अन्विष्टं, कोश में इतना सब कुछ मिला। तर्हि संवत्सरः इत्युक्ते ऋतूनाम् आश्रयः इति चिन्तयामि। ऋतुओं का आश्रय है। पुनः ऋतवः अत्र संवसन्ति इति संवत्सरः। तर्हि ऋतु शब्दस्य अर्थः किमस्ति? ऋतु शब्दस्य अर्थं पश्यामः चेत् सम्यक् ज्ञायते। अधुना ऋतु इत्युक्ते आर्तेश्च तुः, उणादिसूत्रेण कालविशेषः, कोई कालविशेषः। स तु षड्विधः, यथा मार्गपौषौ हिमः। अधुना इत्युक्ते ऋतुः इत्युक्ते विविध तत्र काल विविधरूपं भवति, तस्यैव पैटर्न भवति, बार बार एक ही पैटर्न घूमता रहता है। तस्य कृते वयं ऋतवः, यथा वर्षा ऋतुः इति अधुना अस्ति चेत् अग्रिम षट् तत्र 12 वर्षानन्तरं 12 मासानन्तरं पुनः वर्षा ऋतुः आगच्छति। फिर से वही वैसे ही आता है, किंचित परिवर्तनं भवेत्, किन्तु तादृशं साइकल पुनः पुनरावर्तनं भवति। तदर्थं ऋतवः इति गणनां कृत्वा स्थापितमस्ति। एतद्विषये
किं वैज्ञानिकाः किं वदन्ति, संवत्सरः इयर् भवतु, टैम् इति यत्किमपि वदामः, दिनम् इति वदामः, तत्तु केवलं सापेक्षमस्ति, सापेक्षकल्पना अस्ति इति वदन्ति। सा कल्पना मात्र है। टाइम ये ऐसा चीज है, वो केवल कल्पना मात्र है, केवलं कल्पना मात्रम् अस्ति इति वैज्ञानिकानाम् एवं मतम् अहं श्रुतवान्। यथा एकं दिनम् इत्यपि सूर्य पृथिव्येः भ्रमणादि आधारेण, पृथिव्याः भ्रमणाधारेण कल्पितम् अस्ति दिनं रात्रिः इति कालस्य गणना। एकं दिनं वन् डे इति, फुल् डे इति। अनन्तरं दिनरात्रिगणना एवम् अस्ति। सप्ताहगणना अपि तत्र किमपि तत्र सोमादिवासराः केन आधारेण एतत् सर्वं निर्मितम् इति सम्यक् न जानामि, ज्योतिर्विदाः वदन्ति तद्विषये। किसके आधार से साथ ही सप्ताह क्यों रचा गया है, किमर्थम् 8 सप्ताहः भवति, मासः एवं न्यूनः भवति चेत् का समस्या, अथवा एकस्मिन् मासे केवलं सप्ताहत्रयं, 3 ही दिन एक हफ्ते में, ऐसा न क्यों नहीं, अथवा 8 दिनानि किमर्थं नास्ति इत्यादि विषये एकवारं द्रष्टव्यं, किमर्थं सप्ताहः अस्ति इति। पुनः तत्रापि सापेक्षमस्ति, वो भी ग्रहों को गणना करके नक्षत्रादीनां गणनां कृत्वा तदनुसारेण वयं कल्पितवन्तः इति। एषा कल्पना, कालस्य कल्पना। सापेक्षम् इति शब्दस्य अर्थं जानन्ति खलु? पुनः एतादृश दिनमेव कल्पितमस्ति, एतादृशकल्पितेन दिनेन वयं किं कुर्मः, तत्र एवं कुर्मः इति, किं संवत्सरस्य इतोपि कल्पना। कल्पित दिनों के गणना से एक मास की कल्पना होता है, मास की कल्पनाओं से एक संवत्सर की कल्पना होता है। एवं वदन्ति यत्र सूर्य चंद्र नक्षत्रादि एतादृश पदार्थाः एव न भवन्ति, किमपि नास्ति, तादृश पदार्थे पश्यामः चेत् तत्र भवन्तः किञ्चित् गतवन्तः, तत्र बैक्टीरिया अपि नास्ति, बैक्टीरिया भी नहीं है, किमपि नास्ति, तादृशस्थाने भवन्तः गतवन्तः, भवतां शरीरमपि तादृशस्थानं सोढुं शक्यमस्ति इत्येव चिन्तयामः। शरीर भी वैसे है, तेन भवतां कॉन्शियसनेस मध्ये कोऽपि नष्टः न भवति। आप कॉन्शियस होकर वैसे स्थान को देख सकते हैं, तादृश स्थानं द्रष्टुं शक्नुवन्ति इति यदि कल्पयामः। सूर्यः नास्ति, चन्द्रः नास्ति, किमपि नास्ति, तर्हि तदा कालः कथम् इति प्रश्नः भवति, तदा कालः कथं भवति इति तद्विषये न ज्ञायते। पुनः केचन तत्र जन्तवः भवन्ति खलु, यथा कैट इति, बिल्ली, तस्य कृते वयं शीघ्रं किमपि समीपे आगच्छति चेत् शीघ्रं तस्य एक्टिव् भवति, तस्य सः किमपि समीपम् आगच्छति चेत् शीघ्रं कूर्दनं करोति, जल्दी कूद जाता है। एतावत् शीघ्रं तत् वस्तु आगच्छति, शीघ्रमेव कूर्दति, तस्य कृते शीघ्रं यदस्ति तस्यापि ज्ञानं भवति, तदपि शीघ्रं प्रतिक्रियां ददाति। तदेव अस्माकं कृते तदेव वस्तु शीघ्रम् अस्माकं समीपे आगच्छति चेत् अस्माकं प्रतिक्रियाकरणात् पूर्वमेव तत् ताडयति। तस्य कृते समयः यत् साधारणः अस्ति, अस्माकं कृते तद् वेगः अस्ति, स्पीड, समय स्पीड से हमारे लिए चल रहा है, उसके लिए वो साधारण है, बहुत स्पीड नहीं है। इत्युक्ते एवं कालस्य विषये सर्वेषाम् अनुभवः किञ्चित् भिन्नः भिन्नः अस्ति इति भासते। आपके लिए काल का अनुभव भिन्न है, भवतां कृते कालस्य अनुभवः भिन्नः अस्ति,
मम कृते कालस्य अनुभवः भिन्नः अस्ति। पुनः तत्र किमपि उत्सव सर्वेषां जीवने विविध कालघट्टः इति भवन्ति खलु, विविध परिवर्तनम् इत्यादि भवति। सभी के जीवन में अलग अलग घटना होते हैं, अलग अलग परिस्थितियाः भवन्ति। तदनुगुणमपि कालस्य किञ्चित् भिन्नमेव अनुभवः इति भासते खलु। कालस्य सर्वेषां यथा अधुना मम जीवने बाल्यादारभ्य अध्ययनं कृतं, एषः कालः एषः कालः एषः कालः एवम् आसीत्, सः कालः एवम् आसीत् इति। तर्हि तथैव एतत् सर्वेषां कृते पृथिव्यां विद्यमानानाम् अथवा सौरमंडले ये वयं विद्यमानाः स्मः, सौरमंडल में जो हम विद्यमान हैं, सभी लोग एक हैं इत्युक्ते वयं सर्वे सौरमंडले विद्यमानाः इति सर्वेषां सामान्य धर्म अस्ति, समान धर्म है आपके अंदर, मेरे अंदर और सभी यहाँ वास करने वालों के अंदर। तर्हि एतत् समान धर्मम् अनुसृत्य वयं सर्वे समान व्यवहारं कुर्मः, समान धर्म को अनुसरण करके समान व्यवहार कर रहे हैं, उसको संवत्सर कह रहे हैं, संवत्सरम् इति वदामः। किन्तु सर्वान्ते सः तु कालः एव अस्ति। पुनः आइंस्टीन वदति कालः सापेक्षः एव अस्ति, सापेक्ष ही है, काल तो सापेक्ष है, कल्पित है, किंतु एतस्य प्रभावे नागंतव्यम चेत, इसके प्रभाव में नहीं आना है तो लाइट स्पीड में लाइट तत्र स्पीड ऑफ लाइट इति यदस्ति, यावद् वेगेन सूर्यात् अत्र पृथिवीं लाइट तस्य प्रकाशः समागच्छति, लाइट यहाँ तक आ जाता है, जितने स्पीड से लाइट जाता है तावद् वेगेन, उतने स्पीड से तावद् वेगेन यदि तत्र गच्छामः, श्रूयते वा? श्रूयते। तावद् वेगेन यदि वयं गच्छामः तर्हि कालप्रभावेण वयं नागच्छामः इति प्राक्टिकली असिद्धमस्ति, किन्तु थियरिटिकली एतत् सिद्धं भवति इति वदति सः। थियरिटिकली श्रूयते। अधुना श्रूयते खलु? ऐन्स्टीन् वदति थियरिटिकली, प्राक्टिकली न भवति, किन्तु थियरिटिकली यदि वयं तत्र एतस्य वेगेन गच्छामः, कस्य वेगेन, प्रकाशवेगेन यदि भ्रमणं कुर्मः, प्रकाश के वेग से भ्रमण करते हैं, तो कालस्य प्रभावः अस्माकम् उपरि न भवति इत्येवं सः थियरिटिकली सिद्ध कृतवान्। तद्विषये भौतिक तत्र अध्ययनं ये कुर्वन्ति ते सम्यक् वदेयुः, तद्विषये द्रष्टुं शक्नुमः, किन्तु एतत् थियरिटिकली सिद्धमस्ति इति। एतद् वेगेन यदि गच्छामः, यदि बालकः 2 साल के बालक सेम किं वदन्ति, ट्विन्स् इति वदन्ति खलु, एकं बालकं वयं तत्र प्रकाशवेगेन यदि 20 वर्षाणि तत्र पृथिव्यां 20 वर्षाणि भवन्ति, एषः तावदेव कालम, उतने ही काल के लिए वो प्रकाश की वेग से भ्रमण करता है। कुत्र भ्रमणं करोति, संपूर्णं तत्र कुत्रापि भ्रमणं कृत्वा आगच्छति, प्रकाश की वेग से भ्रमण करके यहाँ पृथ्वी में आ जाता है। यदि आगच्छति तर्हि ट्विन्स् मध्ये एकः 20 वर्षीयः भवति, अपरः तत्र वर्षद्वयस्य एव बालकः भवति इति। 2 साल का ही बालक होता है, एक और 20 साल का बन जाता है। एतत् थियरिटिकली सिद्धमस्ति इत्येवं ते वदन्ति। इत्युक्ते कालस्य विषये एवं बहवः वैज्ञानिकानाम् एवम् अस्ति, कालः कलयतामहम् इत्येवं भगवद्गीतायामपि अस्ति। मैं जो गणना करते हैं उनके लिए काल हूँ मैं, कालः अस्ति।
जो कलन कर रहे हैं, काउंटिंग कर रहे हैं, गणना, उनके काल में ही हूँ, अहमेव अस्मि इत्येवम्। तर्हि कालः इति विषये यदि चिन्तयामः तर्हि बहु गभीरचिन्तनं भवेदिति भासते। तर्हि संवत्सरः स एव कालः एव स एव, इत्युक्ते सर्वेषाम् आश्रयः कालः खलु, सभी का आश्रय काल है। तर्हि महाकालः एवम् उच्यते। तर्हि समयः अपि स एव इत्येव, अथवा कालातीतः इत्यपि वदन्ति खलु एतस्मै, कालातीत भी कहा जाता है। यथा संवत्सरः, संवत्सरस्यापि संवत्सरः भवति वा? काल का भी कुछ काल होता है क्या? कालस्यापि किमपि काल भवति वा? एतावत् कालं टाइम रहता है, उसके बाद टाइम नहीं रहेगा। हाँ, तथापि न भवितुमर्हति। इत्युक्ते कालातीतमस्ति एतदपि, कालोऽपि कालातीतः, परमात्मा तादृशः कालः, स्वयमेव कालः अस्ति इत्येवं। संवत्सर इति एकं कालः एव स एव, तत्र कालस्य एकं रूपमस्ति संवत्सरः, उस काल का एक स्वरूप है संवत्सर। तस्यैव कालस्य एकं स्वरूपमस्ति मम दिनं रात्रिः इति, दिन और रात ये उसी काल का एक स्वरूप है। तर्हि एवम् अस्ति। पुनः अस्माकं बुद्धिः, हमारा बुद्धि ये सबको कल्पना करने का सामर्थ्य रखता है, एतत् सर्वं कल्पितुं सामर्थ्यमस्ति। यथा अद्य प्रातः सूर्योदयः सञ्जातः इति स्मरणे भवति रात्रिपर्यन्तं। पुनः पूर्वं वृष्टिकालः आसीत् इति स्मरणे भवति, अतः अधुना वृष्टिकालः अस्ति, तर्हि एकः संवत्सरः इति कल्पनां कुर्मः। यदि अस्माकं स्मरणशक्तिः एव तादृशं नास्ति, तादृश क्रियेचर्स् इति वदामः, चिन्तयामः, पूर्वतनवृष्टिकालस्य स्मरणे नास्ति, प्रतिवर्षं वृष्टिकालः इति यद् भवति तत् नूतनमेव भवति, नया ही होता है। तर्हि तत्र तदनुगुणं वयं व्यवहारं कुर्मः, हमारे जो सामर्थ्य है उसके अनुसार व्यवहार करते हैं, किंतु सत्यं यदस्ति तस्य दर्शनार्थं बहु गभीरदृष्टिः अपेक्षते इति अस्ति। अस्तु, अधुना एतद्विषये यथा शक्ति चिन्तितमस्ति, यथा बुद्धिः चिन्तितम्, अग्रे संवत्सरः, दिनम् इति, व्यालः, प्रत्ययः, सर्वदर्शनः इत्यादि विषये वयम् अग्रे श्वः चर्चां कुर्मः। अस्तु वा? अस्तु। तत्र कालस्य विषये केचन श्लोकाः सन्ति चेत् सङ्ग्रहणं कुर्वन्ति वा, यदि समयः अस्ति? कालस्य विषये कुत्र कुत्र कः कः श्लोकः अस्ति इति मह्यं द्रष्टुम् इच्छा जायते। एकं श्लोकं कुत्रापि श्रुतवान्, बहु सम्यक् आसीत् कालविषये। कालो दशति, किं किमस्ति, एकमस्ति कालस्य विषये, अहं पश्यामि, बहु सम्यक् तत्त्वं तत्र बोधितम् आसीत् इति स्मरणे आगतं। कियत् सुन्दरम् अस्ति इति। कालः कालो जगद्भक्षकः इति एकं तत्र आगच्छति, कालो जगद्भक्षकः इति, काल जगत को भक्षण करने वाला है। एवं अद्भुत विषयः अस्ति। सामर्थ्यं तु नास्ति, अल्पसामर्थ्यं तद्विषये, महद्विषयस्य चिन्तनार्थम् अल्पं सामर्थ्यं। यथा बहुत बड़े बोर्ड में लिखने के लिए एक छोटा सा चॉक पीस दे दिया तो कितना मुश्किल होता है, तथैव अस्ति। इन्स्ट्रुमेंट अस्ति, कथं मानवशरीरेण सर्वं ज्ञातुं शक्यते इति वदन्ति, तदपि कथम् इति न ज्ञायते, किन्तु कालः अस्ति, पश्यामः कथं किम् इति। श्वः इति काले, श्वस्तने काले, काले अवलोकनं कुर्मः।
अधुना समापयामः, आज समाप्त करते हैं। अस्तु। श्रीकृष्णार्पणमस्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीकृष्णार्पणमस्तु। धन्यवाद।